नमस्काराः सुहृदः। सिद्धान्तकौमुद्याः द्वादिप्रकरण पाठे अद्य 32अधिकैकशततमे भवतां समेषां स्वागतम् अस्ति। विगते पाठे गाहु विलोडने इति धातोः लटि लकारे लिटि लकारे च रूपाणि साधनिका पूर्वकम् उक्तानि। अग्रे अस्य धातोः लुटि लकारे रूपाणि सर्वाणि उच्यन्ते। प्रथमम् इडागम पक्षे, ततः इडागमाभाव पक्षे। यतो हि धातोः उदित्वात् इड विकल्पेन भवति। स्वरति सूति सूयति धूयुदितो वा इति सूत्रेण। अतः इडागम पक्षे लुटि रूपाणि भवन्ति। गाहिता गाहितारौ गाहितारः, गाहितासे गाहितासाथे गाहिताद्वे, गाहिताहे गाहितास्महे गाहितास्महे। इड भाव पक्षे गाह ता इत्यस्याम् अवस्थायां हकारस्य होढः इति ढत्वे गाढ ता, ढकारात् परस्य तकारस्य झषस्तथोर्ध्वोधः इति सूत्रेण धकारादेशे गाढ धा, धकारस्य स्थाने ढकार योगे ष्टुनाष्टुः इति ष्टुत्वेन ढकारादेशे गाढ ढा अस्यां स्थितौ ढकारे परे पूर्व ढकारस्य लोपार्थं सूत्रमस्ति। ढोढे लोपः। लिटि लकारेपि अस्य प्रयोगः अस्ति सूत्रस्य। तत्रापि लोपः कृतः। कस्मिन् प्रयोगे? जघाढ्वे इत्यत्र। तथैव अत्रापि ढकारे परे पूर्वस्य ढकारस्य धातोरवयवस्य लोपो भवति। पूर्व ढकार लोपे किं रूपं जातं? गा ढा। प्रथम पुरुषैकवचने सिद्धं रूपं गाढा। एवमेव अन्यानि रूपाणि भवन्ति। गाढ़ा गाढ़ारौ गाढ़ारः, गाढ़ा से गाढ़ा साथे गाढ़ा द्वे, गाढ़ा हे गाढ़ा स्वहे गाढ़ा स्महे। लृटि इडागम पक्षे गाहिष्यते गाहिष्येते गाहिष्यन्ते, गाहिष्यसे गाहिष्येथे गाहिष्यद्वे, गाहिष्ये गाहिष्यावहे गाहिष्यामहे। इडागमा भावे गाह स्य ते अस्यां स्थितौ हकारस्य होढः इति ढत्वे, गकारस्य एकाचो बशो भष झषन्तस्य ध्वोः इति सूत्रेण स्य प्रत्ययावयवे सकारे परे किं भवति? भष भावेन गकारस्य स्थाने घकारादेशो भवति। वर्ग चतुर्था। भषभावे कृते रूपं जातं किम? घाढ। घाढ अग्रे स्यते। ढकारस्य षढोः कहसि इति सूत्रेण ककारादेशः। घाक् स्यते, ककारात् परस्य सकारस्य स्थाने षत्वे मूर्धन्यादेशे आदेश प्रत्यययोः इति। ककारस्य षकारस्य च उभयोः वर्णयोः योगे वर्णः संपद्यते षकारः। तर्हि रूपं जातं घाक्ष्यते। रूपाणि भवन्ति लृटि लकारे घाक्ष्यते घाक्ष्येते घाक्ष्यन्ते, घाक्ष्यसे घाक्ष्येते घाक्ष्यद्वे,
घाक्ष्ये घाक्ष्यावहे घाक्ष्यामहे। लोटी गाहताम गाहेताम गाहन्ताम गाहस्व गाहेताम गाहध्वम गाहै गाहावहै गाहामहे। लङि अगाहत अगाहेताम अगाहन्त अगाहथाः अगाहेथाम अगाहध्वम अगाहे अगाहावहि अगाहामहि। विधिलिंगी गाहेत गाहेयाताम गाहेरन गाहेथाः गाहेयाथाम गाहेध्वम गाहेय गाहेवहि गाहेमहि। आशीर्लिंगी इडागम पक्षे गाहिशीष्ट गाहिशीयास्ताम गाहिशीरन गाहिशीष्ठाः गाहिशीयास्थाम गाहिषीध्वम गाहिषीध्वम गाहिषीय गाहिषीवहि गाहिषीमहि। इडागमा भावे गाह अग्रे सी स त एवं स्थितिरस्ति। हकारस्य होढः इति ढत्वे गकारस्य एकाचो बशो भष झषन्तस्य स्धोः इति भष भावेन घकारादेशे। ढकारस्य षढो कः सि इति ककारादेशे। ककारात् परस्य प्रत्ययावयवस्य सकारस्य आदेश प्रत्यययोः इति मूर्धन्यादेशे। सुटः सकारस्यापि मूर्धन्यादेशे। मूर्धन्य शकार योगे तकारस्य ष्टुत्वेन टकारादेशे। क श वर्णयोः योगे क्ष इति रूपे जाते। धातु रूपम संपन्नम किम घाक्षिष्ट। अन्यानि रूपाणि घाक्षिष्ट घाक्षीयास्ताम घाक्षीरन घाक्षिष्ठाः घाक्षीयास्थाम घाक्षीध्वम घाक्षीय घाक्षीवहि घाक्षीमहि। लुङि लकारे प्रथमम इडागम पक्षे रूपाणि वक्तव्यानि। इडागम पक्षे रूपाणि भवन्ति अगाहिष्ट अगाहिषाताम अगाहिषत अगाहिष्ठाः अगाहिषाथाम अगाहिध्वम अगाहिध्वम अगाहिषि अगाहिष्वहि अगाहिष्महि। इडागमा भावे अगाह स त इति रूपम् अस्ति। सकारस्य झलो झलि इति लोपो भवति। तर्हि अगाह त इति रूपं स्थितं। हकारस्य होढः इति ढत्वे अगाढत ढकारात् परस्य तकारस्य झषस्तथोर्धोधः इति धकारादेशे। धकारस्य स्थाने ष्टुत्वेन ढकार योगे ढकारे अगाढ ढ पूर्व ढकारस्य ढोढे लोपः इति सूत्रेण लोपे रूपं जातम् अगाढ। द्विवचने आतामि परे सिचः सकारस्य लोपो न भवति। अतः स्थितिरस्ति अगाह स आताम अगाह साताम एवं स्थितिरस्ति। तत्र हकारस्य ढत्वे सकारे परे धातोः गकारस्य स्थाने भष भावेन ढकारादेशे। अघाढ साताम ढकारस्य षढोः कहसि इति कत्वे अघाक साताम सिचः सकारस्य षत्वे मूर्धन्यादेशे। कश वर्णयोः योगे क्ष इति रूपे रूपं जातम् अघाक्षाताम्। एवमेव बहुवचने अघाक्षत तत्र झस्य आत्मने पदे श्वनतः इति अदादेशो भवति। सिचः सकारात् परस्य झस्य झोन्तः इति अन्तादेशं बाधित्वा आत्मने पदे श्वनतः अनकारात् परस्य झस्य अदादेशः स्यात्। अदादेशे कृते रूपं जायते अघाक्षत। सर्वा प्रक्रिया अघाक्षाताम् इतिवत्। मध्यम पुरुषैक वचने
थासि अगाह स थास इत्यत्र सिचः सकारस्य झलो झलि इति लोपे प्रथम पुरुषैक वचनवत् रूपम साधनीयम् अगाह थास हकारस्य ढत्वे ढकारात् परस्य थासः थकारस्य झषस्तथोर्धोधः इति धकारादेशे धकारस्य ष्टुत्वे ढकारे पूर्व ढकारस्य धात्ववयवस्य ढोढे लोपः इति लोपे अगाढास इति रूपम् सकारस्य ऋत्वे विसर्गे अगाढाः इति रूपम् द्विवचने आथामि प्रथम पुरुष द्विवचनवत् अघाक्षाथाम बहुवचने ध्वमि धिच इति सकार लोपे अगाह ध्वम हकारस्य ढत्वे गकारस्य भष्भावेन घकारादेशे अगाढ ध्वम ध्वमः धकारस्य ष्टुत्वेन ढकारे पूर्व ढकार लोपे अगाढ्वम इति रूपम् उत्तम पुरुषैक वचने इति अगाह स इ अगासी अत्र हकारस्य ढत्वे अगाढ सी ढकारस्य कत्वे अघाक्षि सकारस्य मूर्धन्यादेशे क श वर्णयोः योगे क्ष इति रूपे सम्मेलने अघाक्षि इति रूपम् एवं द्विवचने बहुवचने च अघाक्ष्वहि अघाक्ष्महि एवं प्रकारेण रूपाणि सिद्ध्यन्ति अगाढ अघाक्षाताम् अघाक्षत अगाढाः अघाक्षाथाम् अगाढ्वम् अघाक्षि अघाक्ष्वहि अघाक्ष्महि इडभावे रूपाणि इडागम पक्षे तु पूर्वमेव रूपाणि उक्तानि अग्रे लृङि लकारे इडागम पक्षे रूपाणि अगाहिष्यत अगाहिष्येताम् अगाहिष्यन्त अगाहिष्यथाः अगाहिष्येथाम् अगाहिष्यध्वम् अगाहिष्ये अगाहिष्यावहि अगाहिष्यामहि इडागमा भावे अघाक्ष्यत अघाक्ष्येताम् अघाक्ष्यन्त अघाक्ष्यथाः अघाक्ष्येथाम् अघाक्ष्यध्वम् अघाक्ष्ये अघाक्ष्यावहि अघाक्ष्यामहि या लृटि प्रक्रिया इडागमा भाव पक्षे सैव प्रक्रिया लृङि अपि एवं गुहु धातोः सर्वाणि रूपाणि सर्वेषु लकारेषु उक्तानि अग्रे धातुरस्ति गाहु धातोः रूपाणि आसन् अग्रे धातुरस्ति गृहु गर्हणे अयमपि उदित वर्तते उदित्वात् अस्यापि इड् विकल्पेन भवति अयं धातुः ऋडिदुपधः वर्तते उपधायां ऋडिकारः ह्रस्वः वर्तते लघुः वर्तते अतः लघुपधत्वात् शपि परे ऋडिकारस्य गुणो भवति रप्रत्वे अर आदेशो भवति अतः लटि रूपाणि भवन्ति गर्हते गर्हेते गर्हन्ते गर्हसे गर्हेथे गर्हद्वे गर्हे गर्हावहे गर्हामहे धातुरस्ति ग्रहणार्थकः परन्तु गर्हते इति रूपेण प्रतीयते यद् गर्हार्थकः गर्हा निंदा निंदार्थकः स्यात् लिटि जगृहे इति रूपं भवति ग्रंथे उल्लिखितम् अपि गर्हते जगृहे गृह धातोः लिटि लिटः स्थाने तादेशे प्रथम पुरुषैक वचने तस्य स्थाने एषादेशे धातोर द्वित्वे
पूर्वस्य अभ्यास संज्ञायाम अभ्यासे उरत इति अत्वे रप्रत्वे हलादिशेषे गकारस्य कुहोश्चुः इति चुत्वे जकारे जकारस्य जस्त्वेन अभ्यासे चर्च इति सूत्रेण पुनः जकारादेशे ज गृह ए उपधा गुणस्य निषेधो भवति किंति च इति यतो हि असंयोगाल्लिट् कित् इति सूत्रेण लिटः आदेशः असंयोगात् परत्वात् कित् भवति असंयोगात् परः अपित् लिट् कित् स्यात् इति असंयोगाल्लिट् कित् इति सूत्रस्य अर्थः अस्ति। गृह इत्यत्र तु संयोगः नास्ति, अतः असंयोगात् परः यः लिट् तवातां झ इत्यादि लिडादेशः तस्य कित् संज्ञा भवति कित्वात् तस्मिन् परे किङिति च इति उपधा गुण निषेधो भवति। अतः गुणाभावे रूपं भवति जगृहे। अत्र अस्ति प्रश्नः अस्ति जगृहे इत्यत्र परत्वात् गुणेन भाव्यम् अयं प्रश्नः भवितुम् अर्हति। कः प्रश्नः? तस्य आदेशः यः एष तस्मिन् परे गृहधातोः उपधाभूतः यः ऋडिकारः तस्य पुगन्त लघुपथस्य च इति सूत्रेण गुणः कथं न भवति? भवन्तः वदिष्यन्ति यत् लिडादेशस्य कित् संज्ञा अस्ति असंयोगाल् लिट् कित् इत्यनेन, परन्तु एकस्मिन्नेव काले कित् संज्ञायाम् अपि प्राप्तायां गुणे चापि प्राप्ते केन भवितव्यं गुणेन वा कित्वेन वा इति प्रश्नः अस्ति। तत्र विप्रतिषेधे परं कार्यम् इत्यनेन परत्वात् कित् संज्ञां बाधित्वा गुणेन भाव्यम्। कित् संज्ञा नित्या अस्ति इति तु अत्र वक्तुं न शक्यते। ऋदुपधे धातौ एवं वक्तुं न शक्यते। इदुपधे उदुपधे तु वक्तुं शक्यते यत् कृतेपि गुणे कित् संज्ञा भविष्यति अकृतेपि गुणे कित् संज्ञा भविष्यति। अतः कृताकृत प्रसंगितया नित्यत्वात् गुणं बाधित्वा पूर्वं कित् संज्ञा भवति। कित् संज्ञायां जातायां किङिति च इति निषेधो भवति। अतः गुणो न प्रवर्तते इति इदुपधे वक्तुं शक्यम् उदुपधे वक्तुं शक्यं किन्तु ऋडिदुपधे वक्तुं न शक्यं। कुतः? यतः यदि गुणः स्यात् तर्हि उपधाभूतस्य ऋडिकारस्य रपरत्वेन अर इति गुणो भविष्यति। अर इति गुणे कृते धातुरूपं किं भविष्यति? गर्ह। तत्र तु रेफहकारयोः संयोगः जातः। अतः संयोगात् परत्वात् लिडादेशस्य कित्वं न प्राप्नोति। अतः यथा कित्वे अकृते गुणः प्राप्तुम् अर्हति किन्तु कित्वे कृते गुणः प्राप्तुं न अर्हति, अतः गुणः अनित्यः। तथैव गुणे अकृते कित् संज्ञा प्राप्नोति किन्तु गुणे कृते संयोगात् परत्वात् कित् संज्ञापि न प्राप्नोति इति। यथा गुणः अनित्यः तथैव कित् संज्ञापि अनित्या। द्वयोः अनित्ययोः युगपत् प्राप्तौ विप्रतिषेधेन विप्रतिषेधे परं कार्यम् इति सूत्रेण परत्वात्
गुणः एव स्यात्। कथं किमिति च इति गुणनिषेधः अत्र कृतः इति अस्ति प्रश्नः। तस्य प्रश्नस्य उत्तररूपेण इदं वार्तिकम् उल्लिखितम्। वार्तिककारो वदति ऋडिदुपधेभ्यो लिटः कित्वं गुणात् पूर्व विप्रतिषेधेन। परम इष्टं कार्यं यत्र परम भवति इष्टं तत्र परकार्यं भवति, यत्र पूर्वमेव भवति इष्टं विप्रतिषेधे तत्र पूर्वकार्यम् अपि भवति। अत्र गुण कित्वयोर्मध्ये गुणं बाधित्वा कित्संज्ञैव भवति पूर्व विप्रतिषेधेन इति वार्तिककारो वदति। कुत्र ऋडिदुपधेभ्यः धातुभ्यः, ये धातवः ऋडिदुपधः सन्ति, तेभ्यः धातुभ्यः परस्य लिटः कित्वं भवति गुणात्, गुणं बाधित्वा, गुणापेक्षया परम अपि गुणं बाधित्वा पूर्व विप्रतिषेधेन, पूर्वस्यैव इष्टतया अत्र किं भवति कित्संज्ञैव भवति, न तु गुणः। इदुपदेषु उदुपदेषु तु नित्यत्वात् गुणं बाधित्वा कित्संज्ञा प्रवर्तते, परं ऋदुपदेषु कित्वस्य नित्यत्वं नास्ति। अतः तत्र कित्संज्ञायाः प्रवृत्त्यर्थं वार्तिककारेण इदं वार्तिकं विरचितम्। अनेन वार्तिकेन गुणं बाधित्वा पूर्वं कृत्संज्ञा भवति, कित्संज्ञा भवति, कित्संज्ञायां जातायां किति परतः किङिति च इति गुणनिषेधो भवति। अतः गुणनिषेधे कृते रूपं सिद्ध्यति जगृहे। अन्यानि रूपाणि जगृहे, जगृहाते, जगृहीरे। मध्यम पुरुषैक वचने थासः स्थाने से इत्यादेशे तस्य वलाद्यार्धातुकत्वात् आर्धातुकस्य वलादेः इति नित्यम् इडागमं बाधित्वा धातोः उदित्वात् स्वरति सूति सूयति धूयोदितो वा इति सूत्रेण विकल्पेन इडागमे इडागम पक्षे जगृहिषे इति रूपम्। से इति सकारस्य मूर्धन्यादेशो भवति। तो इडागम पक्षे रूपम् अस्ति जगृहिषे। इडागमा भावे किं रूपं भविष्यति, तद् रूपम् अपि उल्लिखितं ग्रंथकारेण स्वयमेव। जगृहिषे जगृक्षे, जगृह अग्रे वर्तते से, हकारस्य होढ इति धत्वं सैव प्रक्रिया यागाः धातु प्रकरणे उक्ता। गकारस्य भष्भावेन घकारः, ढकारस्य षडोः कहसि इति ककारादेशः, प्रत्ययावयवस्य सकारस्य मूर्धन्यादेशः, कष वर्णयोगे क्ष इति रूपं, तर्हि रूपं जातं जगृक्षे। द्विवचने आथामि जगृहाते, बहुवचने इडागमा भावे जगृह द्वे इति स्थितौ, हकारस्य ढत्वे गकारस्य भष्भावेन घकारादेशे जघृढ द्वे धकारस्य ष्टुत्वेन ढकारे पूर्व ढकारस्य ढोढे लोप इति लोपे रूपं भवति जघृढ्वे। उत्तम पुरुषे जगृहे जगृह्वहे जगृह्महे। एवं प्रकारेण लिटि सर्वाणि रूपाणि द्वयोः अपि पक्षयोः, इडागम पक्षेपि इडागमा भावेपि निगदितानि। एवमेव
लुटि अपि द्विविधानि रूपाणि भवन्ति। इडागम पक्षे धातुः उपधायाः गुणे कृते गर्हिता गर्हितारौ गर्हितारः गर्हितासे गर्हितासाते गर्हिताद्वे गर्हिताहे गर्हितास्महे गर्हितास्महे। इडागमा भावे गर्हता इत्यत्र हकारस्य ढत्वे गर्ढता ढकारात् परस्य तकारस्य झषस्तथोर्ध्वोधः इति धकारादेशे धकारस्य ष्टुत्वे गर्ढढा पूर्व ढकार लोपे गर्ढा एवं रूपाणि भवन्ति। गर्ढा गर्ढारौ गर्ढारः गर्ढासे गर्ढासाथे गर्ढाद्वे गर्ढाहे गर्ढास्महे गर्ढास्महे। एवं लिटि इडागम पक्षे गर्हिष्यते गर्हिष्येते गर्हिष्यन्ते गर्हिष्यसे गर्हिष्येते गर्हिष्यद्वे गर्हिष्ये गर्हिष्यावहे गर्हिष्यामहे। इडागमा भावे गर्हस्य ते इत्यत्र हकारस्य ढत्वे गर्ढस्य ते गकारस्य भष भावेन घकारे घर्ढस्य ते ढकारस्य षडोः कहसि इति कत्वे घर्कस्य ते सकारस्य मूर्धन्यादेशे कष योगे क्ष इति रूपे सम्मेलने घर्क्ष्यते एवं अग्रे घर्क्ष्येते घर्क्ष्यन्ते घर्क्ष्यसे घर्क्ष्येते घर्क्ष्यद्वे घर्क्ष्ये घर्क्ष्यावहे घर्क्ष्यामहे एवं रूपाणि जातानि। लोटि गर्हताम गर्हेताम गर्हन्ताम गर्हस्व गर्हेताम गर्हध्वम गर्है गर्हावहै गर्हामहै। विधिलिंगी गर्हेत गर्हेयाताम गर्हेरन गर्हेथाः गर्हेयाथाम गर्हेध्वम गर्हेय गर्हेवहि गर्हेमहि। आशीर्लिंगी लुंगी च रूपाणि अग्रिमे पाठे वक्ष्यन्ते। अद्य अत्रैव भवतु पाठविरामः। ओम शांति शांति शांति।